हरिः ओम् श्रीमन्नारायणीमु अरवति एडव दशकमु श्रीकृष्ण अन्तर्धानमु गोपिकान्वेषणं स्फुरत्परानन्दरसात्मकेन स्फुरत् परमपदानन्दरसात्मकेन त्वया समासाधित त्वया समासाधित भोगलीलाः असि ममानन्दभरं प्रपन्नाः असि ममानन्दभरं प्रपन्नाः महान्तमापूर्मदमम्बुजाक्षः महान्तमापूर्मदमम्बुजाक्षः स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानं दभरं प्रपन्नाः महान्तमापुर्मदमङ्गुजाक्षः निलीयते सौ मयि मय्यमायं निली यते सौ मयि मय्यमायम् रमापतिर्विश्वमनोभिरामः रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः इति स्म सर्वाः कविताभिमानाः निरीक्ष्य गोविन्द तिरोहितोभूरिक्ष्य गोविन्दतिरोहितो भूः निलीयते सौमयि मय मायम् रमापतिर्विश्वमनोभिरमः इति स्म सर्वा कलिताभिमानाः निरीक्ष्य भूः राधाभिधां तावद जात गर्वामतिप्रियां राधाभिधां तावद जात गर्वामतिप्रियां मुरारे गोपवधू मुरारे भवानुपादाय गतो विदूरं भवानुपादाय गतो विदूरम् तया सह स्वैरविहारकारी तया सह स्वैरविहारकारी राधाभिधां तावद जात मुरारे भवानुपादाय गतो विदूरम् तया सह स्वैरविहारकारी तिरोहितेथ त्वयि जाततापाः तीरोहिते तिरोहिते ध त्वयि त्वयि जाततापाः तापाः त्वयि जात समं समेताः कमलाय ताक्ष्यः समं समेताः कमलाय ताक्ष्यः वने वने त्वां परिमार्गयन्त्यो वने वने त्वां परिमार्गयन्त्यो विषादमापुर्भगवन्नपारं विषाद पुर्भगवन्न पारम् तिरोहितेथ त्वयि जाततापाः समं समेता कमलाय ताक्ष्यः वने वने त्वां परिमार्गयन्त्यो पारम् चूतः चम्पककर्णिकार हाचूतः चम्पककर्णिकार हा मल्लिके मालति बालवल्यः हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोर किं वीक्षितो नो हृदयैकचोर इत्यादितास्त्वत् प्रवणाविलेपुः विलेपुः इत्यादितावस्प्रवणा विलेपुः हा चोतः चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोर इत्यादितास्वप्रवणा निरीक्षितोऽयं सखि पङ्कजाक्षः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्या कुलमालपङ्क्ति पुरोममेत्या कुलमालपंक्ति त्वां भावना चक्षुषि वीक्ष्य काचित् स्वां भावना चिक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणीं चकारा तापं सखीनां द्विगुणीं चकारा निरीक्षितोऽयं सखि पं कजाक्षः पुरो ममेत्याकुलमालपङ्क्ति त्वां भावना चक्षुषि वीक्ष काचित् तापं सखीनां द्विगुणी चकार। त्वदात्मिकास्ता यमुना तटान्ते ता त्वदात्मिकास्ता यमुना तटान्ते ता तवानु किल चेष्टितानि तवानुचिक्रुः ता चे किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् विचित्य भूतोऽपि तथैव मानात् त्वया वियुक्तां ददृशुश्च राधां त्वया वियुक्तां ददृशुश्च राधां त्वदात्मिकास्थायमुना तटान्ते वानु चैक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया वियुक्तां ददृशुश्च राधां ततः समन्ता विपिने समन्तात् ततः समन्ता विपिने समन्तात् तमोवतारवधि मार्गयन्त्यः तमोऽवतारवधि मार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते पुनर्विमिश्रा यमुना तटान्ते भृशं विलेपुश्च जगुर्गुणांस्ते सं विले पुश्च जयगुर्गुणांस्ते ततः समन्ता विपिने समन्तात् तमोऽवतारावधि मार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते भृसं विले तथाव्यथा सङ्कुलमानसानां तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैक सिन्धो व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहन जगत्रयी मोहनमोहनात्मा मोहन मोहनात्मा त्वं प्रादुरासीरयि रयि त्वं प्रादुरासीरयि मन्दहासि तथा व्यथा संकुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगर्द्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासि सन्दिग्धसन्दर्शनमात्मकान्तं सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्षतन् वः सहसा तदानीं त्वां वीक्षतन् वः सहसा तदानीं किं किं न चक्रुः प्रमदाति भारात् किं किं न चेक्रुः प्रमदाति भारात् सत्वं गदात् पालय मारुतेश सत्वं गदात् पालय मारुते सा सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्यः सहसा तदानीं చక్రు ప్రమదాతి భారాత్ సత్వం గదాత్ పాలయ మారుతే శ్రీకృష్ణ అంతర్ధానము గోపికలు శ్రీకృష్ణునికై వెదుకుట అను అరువతి ఏడవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ